श्रीगुरुभ्यो नमः। Muka Panchashati Aryashatakam 25 to 28. 25. Samshrita Kanchi देशे सरसिज दौर्भाग्य जाग्रदुत्तंसे संविन्मये विलीये सारस्वत पुरुषकार साम्राज्ये। 26. मोदित मधुकर विशिकं स्वादिम समुदाय सार कोदण्डं आदृत काञ्ची खेलनम् आदिमम् आरुण्यभेदमाकलये। 27. उररीकृत काञ्चीपुरीम् उपनिषधर विन्दकुहर मधुधाराम् उन्नं रस्तन कलशीम् उत्सवलहरीम् उपास्महे शम्भोः। 28. एण शिशु दीर्घलोचनम् एण परिपन्ति सन्ततं भजताम् एकाम्रनाथ जीवितम् एवं पददूरमेकम् अवलम्बे। संश्रुतकाञ्चीदेशे सरसिज दौर्भाग्य जाग्रदुत्तंसे संविन्मये विलीये सारस्वत पुरुषकार साम्राज्ये। मोदित मधुकर विशिकं स्वादिम समुदाय सारकोदण्डम् आदृत काञ्ची खेलनम् आदिमम् आरुण्यभेदमाकलये। उररीकृत काञ्चीपुरीम् उपनिषधरविन्दकुहर मधुधाराम् उन्नं रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भो। येन शिशुदीर्घलोचनं येन परिपन्ति सन्ततं भजताम् एकाम्रनाथ जीवितम् एवं पददूरमेखमवलम्बे।